मंगलम ऋषांकरुणाय भीमाय व्याघ्रधर्मां वरदान्ये वसूनां पदये तुभ्यं गौरीकान्ताय शुभं नमः श्री उमामहेश्वर स्वामिने नमो नमः इति ध्यायामि అలావేసండి श्री उमामहेश्वर स्वामिने नमो नमः మల్లారెడ్డి పుష్పాలు ఇత్యావాహయామి श्री उमामहेश्वर स्वामिने नमो नमः रत्नसिंहासनार्थं पुष्पाक्षतां समर्पयामि पुవ్వులు అక్షతలు పట్టుకున్న బాగేయండి బాగుంది स्वामिने नमो नमः पादयोः पाद्यं समर्पयामि श्री उमामहेश्वर स्वामिने नमः हस्तयोः अर्घ्यं समर्पयामि श्री उमामहेश्वर स्वामिने नमः मुखे आगमनीयं समर्पयामि श्री उमामहेश्वर स्वामिने नमः स्थापयामि शुद्धोदकस्नानम् ओम आभविष्यामि भवस्नानमो जतदातन महेरणाय दक्षिणेवसमतमारुतस्य भाजतनः वसतेरिवमातरः तस्मारङ्गमामोय सक्षयाय जनदापोदने धातरः शुद्धोदकस्नानं समर्पयामि स्नानानन्तरं शुद्ध आचमनीयं समर्पयामि मल्लारेड्डी पुष्पाలు अभिवस्त्राः सुभद्रान्येषाभिधनसुधा पूयमानः अभिचन्द्राभक्तमय नवहिरण्याभ्यस्वागतनदोसमः उमामहेश्वर स्वामिने नमो नमः वस्त्रार्थं पुष्पं समर्पयामि